श्रीः श्रीमते रामानुजाय नमः। श्रीमते निगमान्तमहादेशिकाय नमः। श्रीनवनीतकृष्णाष्टकं मन्दस्मितं मधुरकोमललास्यलीलं कन्दर्पकोटिकमनीयकिशोरमूर्तिं कुन्दस्फुरदशनकं कुटिलालकान्तं वन्देयनन्दतनयं नवनीतकृष्णं नाट्यावलोकन कुतूहलिभिः प्रदिष्टं कोट्याकरस्य नवनीतघनं ददानं शाट्या शिरोरुचितया शबलावलग्नं वीट्यालसन्मुखमिमो नवनीतकृष्णं मञ्जीरमञ्जुचरणं मृदुलाङ्गुलीकं पुञ्जीभवन् मधुपपुष्पकलपुष्पमालं कञ्जीवभवनयनमाश्रितदेहभाजां सञ्जीवनं नम मनो नवनीतकृष्णं पूरेण नीलमहसां परिपूर्णगात्रं हारेण मौक्तिकजुषा ह्यतसर्वचित्तं चोरेण मोहितमुनिं दधिकुण्डभाजा पारे गिरं स्तुहि मनो नवनीतकृष्णं पद्मालयाधरणिपालितपार्श्वयुग्मं सद्यास्थितं मणिकनत्कणकाव्यकल्पम् दक्षादिदूरगजनैः परिचर्यमानं विद्वत्कथं वयममुं नवनीतकृष्णं ध्यातं सदा मुनिजनैरभिवृद्धहर्षैः पूतं मुहुर्व्रजवधूजनचुम्बितैस्तैः क्रीतं चनेन शरणागतदीनवाचा स्वीतं श्रिया भजमनो नवनीतकृष्णम् उद्यन्मृगाङ्ककमनीयमुखारविन्दं सद्यस्फुरत्कमलकोमललोचनान्तं यद्यन्नता विलसितं तदुपार्जयन्त मध्यस्मरामि सरसं नवनीतकृष्णं तुङ्गं गुणैरनुपमैरनवद्गन्धैः सङ्गं श्रितेषु सततं स्वयमाददानम् अङ्गं वहन्तमतुलं नवमेघनीलं त्वं गन्तुमर्हसि मनो नवनीतकृष्णं नवनीतकृष्णविषयाम् अवनीसुरभावुकां स्तुति कथयन् सवनीसम्पन्नः स्यात् सवनीसयतिः स एव मुक्तश्च। श्रीनवनीतकृष्णाष्टकं समाप्तम्।